चतुर्दशोऽध्याय श्रीभगवानुवाच इमं विवस्वते योगं उक्तवानां यस्वामने पह मनोरिक्षकदेव एवं परम्परा प्राप्त इमं राजस्य विदु सकालेनैव मता योगो नष्ट परन्तस स एवायमयातेदं योगप्रोक्तः पुरातन भक्तोऽसि मे सखा चेति रमस्यमहेति दूतम अर्जुनोवाच अपरं भवतो जन्म करं जन्म विवसत अथ मेतति जानीया समादो प्रोक्तवानिति बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तानि वेद सर्वाणि रत्तं वेद परन्तप श्रीभगवानुवाच अजोऽपि सन्नद्विजात्मा भूतानां सोऽपि दत्तशीर्षस्थाय सम्भवानाय यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं पवित्राणां साधूनां विनाशाय ततोत्थितः धर्मसंस्थापनार्थाय सम्भवामि जन्म कर्म च मे दिव्यम् एवं योगे च तत्त्वतः त्यक्ता देहो पुनः जन्म नेति सोजन वीतरागभयको मन्मया उपासिता बहो ज्ञान तपसा भूतान् मद्भावमागता ये यथा मा प्रपद्यन्ते तत्सदेव भजामि मम वतु मानवतन्ते मनुष्यापात सर्वथा काक्षतं कर्मणा सिद्धि यजन्त इह देवता क्षिप्रं हि मानुषे लोके सिद्धिं भवति कर्मज चातुर्वर्णमहासुस्तं गुणकर्म विभागस्य तस्य कतारमपि मा विद्यकतारमयम् न मा कर्माणि लिम्बते न मे कर्मफलस्पृहा इति मायोभिजानाते कर्मभिः स बध्यते एवं यात्मा कृतं कर्म पूर्वैरपि मुमुक्षुभिः થઈ ગયું છે ન મા કર્માણિ લિંપન્તે ન મે કર્મફલે સ્પૃહ ઇતિ માયોभिजानाते कर्मभिः स बध्यते एवं यत्मा कृतं कर्म पूर्वैरपि मुमुक्षुभिः इति मायोभिजानाते कर्मभिः स बध्यते किं कर्मेति कवयो पत्रमोहिता तते कर्म प्रवक्ष्यामि यजन्नामोषसे शुभात् कर्मण्यकर्म बोधव्यं च विकर्मण्य अकर्मणस्य बोधव्यो ग्रहणा कर्मणो गति कर्मण्यकर्मय पश्येत् अकर्मय च कर्म स बुद्धिमान् मनुष्येषु स युक्त कृष्ण कर्म कृत् यस्य सर्वे समारम्भा कामा संकल्पवर्जिताः ज्ञानादिदग्नकर्माण्यतमाहु पण्डितं बुधा त्वत्य कर्म त्यक्ता कर्म फलासंग नित्य तृप्तो निराशय कर्मण्यपि प्रवृत्तोऽपि नैव किञ्चित् मोहित निराशीयचितात्मा सर्वपरिग्रह शारीरं केवलं कर्म कुर्वन्नाप्नोति क्लेशः